ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ಇವತ್ತು ಶ್ರಾದ್ದ ಹುಣ್ಣಿಮೆ ಈ ಹುಣ್ಣಿಮೆಯು ಭಾದ್ರಪದ ಮಾಸದಲ್ಲಿ ಬರುದ್ರಿಂದ ಈ ಹುಣ್ಣಿಮೆಯನ್ನು ಭಾದ್ರಪದ ಹುಣ್ಣಿಮೆ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ ಈ ಹುಣ್ಣಿಮೆ ಸುಕರ್ಮ ಯೋಗ ಹಾಗೂ ಧೃತಿಯೋಗದಲ್ಲಿ ಬಂದಿದೆ ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಹಾವೀರ ಅಂದ್ರೆ ಹನುಮಂತ ದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ತಪ್ಪದೆ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ಕೇಳಿ ಯಾಕಂದ್ರೆ ಇದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಹುಣ್ಣಿಮೆ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಮಧ್ಯಾಹ್ನ ಸಂಜೆ ಹಾಗೂ ರಾತ್ರಿ ಮಲಗುವ ಮುಂಚೆ ತಲಾ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದ್ರೆ ಸಕಲ ಪಿತೃದೋಷ ನಿವಾರಣೆಯಾಗುತ್ತದೆ ಶತ್ರು ಕಾಟದಿಂದ ಉತ್ಪನ್ನ ಸಮಸ್ಯೆಗಳು ದೂರವಾಗ್ತವೆ ಮಾನಸಿಕ ಶಾಂತಿ ಲಭಿಸುತ್ತದೆ ಪಿತೃರಿಗೆ ಶ್ರಾದ್ದ ಮಾಡಿದ ಫಲ ಸಿಗುತ್ತದೆ ಸರ್ವ ಅಶುಭ ಫಲಗಳು ನಾಶವಾಗುತ್ತವೆ ಅಸಾಧ್ಯ ಅನ್ನಿಸುವ ಆಸೆಯೂ ಕೂಡ ಈಡೇರ್ತದೆ ಸ್ಮರಣಿ ಶಕ್ತಿ ಹೆಚ್ಚಾಗ್ತದೆ ಘೋರ ಕಷ್ಟಗಳು ಕೂಡ ಪರಿಹಾರವಾಗ್ತವೆ ಮತ್ತು ಸಂಕಟಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಇವತ್ತು ಚಂದ್ರಗ್ರಹಣವೂ ಇದೆ ಈ ಚಂದ್ರಗ್ರಹಣವನ್ನು ರಕ್ತ ಚಂದ್ರಗ್ರಹಣ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ ಈ ಚಂದ್ರಗ್ರಹಣದ ಸೂತಕ ಕಾಲ ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಹನ್ನೆರಡು ಗಂಟೆ ಐವತ್ತ ಏಳು ನಿಮಿಷಕ್ಕೆ ಶುರುವಾಗ್ತದೆ ಹಾಗಾಗಿ ಈ ಸಮಯದ ನಂತರ ಆಹಾರವನ್ನು ಸೇವಿಸಬೇಡಿ ಚಂದ್ರಗ್ರಹಣ ಬಿಡುವ ಸಮಯ ಇವತ್ತು ರಾತ್ರಿ ಅಂದ್ರೆ ಸೆಪ್ಟೆಂಬರ್ ಏಳರ ರಾತ್ರಿ ಒಂದು ಇಪ್ಪತ್ತ ಆರಕ್ಕೆ ಸೆಪ್ಟೆಂಬರ್ ಎಂಟರ ಬೆಳಿಗ್ಗೆ ದೇವರ ಕೋಣೆಯನ್ನು ಶುಚಿ ಮಾಡಿ ದೇವರ ಫೋಟೋ ಅಥವಾ ಮೂರ್ತಿಯನ್ನು ಕೂಡ ಶುಚಿ ಮಾಡಿ ದೇವರಿಗೆ ಗಂಧ ಅರಶಿನ ಕುಂಕುಮವನ್ನು ಹಚ್ಚಿ ಅಗರ್ಬತ್ತಿಯನ್ನು ಹಚ್ಚಿ ತುಪ್ಪದ ದೀಪವನ್ನು ಕೂಡ ಹಚ್ಚಿ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ದಕ್ಷ ಪ್ರಜಾಪತಿ ಯಾವ ದೇವರನ್ನು ಆರಾಧಿಸುತ್ತಿರಲಿಲ್ಲ ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಏ ಶಿವರನ್ನು ಆರಾಧಿಸುತ್ತಿರಲಿಲ್ಲ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವನಜಾಕ್ಷಿ ಜಾಕ್ಸನ್ ವನಜಾಕ್ಷಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ರಕ್ತ ಚಂದ್ರ ಗ್ರಹಣದಲ್ಲಿ ರಕ್ತ ಅನ್ನುವುದು ಯಾವ ಬಣ್ಣ ಎ ಹಸಿರು ಬಣ್ಣ ಬಿ ಕೆಂಪು ಬಣ್ಣ ಸಿ ಬಿಳಿ ಬಣ್ಣ ಡಿ ಕಂದು ಬಣ್ಣ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರಾದ್ದ ಹುಣ್ಣಿಮೆ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಮಹಾವೀರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಓಂ ಘಂಟಾ ಕರ್ಣೋ ಮಹಾವೀರ ನಾಶನಂ ಕುರು ಕುರು ಸ್ವಾಹ ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा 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 ओ ॐ घण्टाकर्णो महावीरा कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनम् कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा कुरु कुरु स्वाहा ॐ घण्टाकर्णो सर्व सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनम् कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा कुरु कुरु स्वाहा ॐ घण्टाकर्णो सर्व सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीर उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो कर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो कर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीर उपद्रवनाशनं कुरुकुरु स्वाहा ओ ओघण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनम् कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरुकुरु स्वाहा घण्टा कर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनम् कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ओ घण्टाकर्णो महावीरा सर्व कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा र्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनम् कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा घण्टा कर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीर सर्व उपद्रवनाशनं कुरुकुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्वौपद्रवनाशनं कुरु कुरु स्वाहा घण्टा कर्णो महावीरा सर्वौपद्रवनाशनं कुरुकुरु स्वाहा ॐ घण्टाकर्णो महावीरा सर्व उपद्रवनाशनं कुरु कुरु स्वाहा